श्रीगणेशाय नमः। ॐ गजाननं भूतगणाधिसेवितं कपित्थजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासम् स्मरे नित्यम् आयुष्यकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च खष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपति स्तोत्रं खड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वागणेशस्य प्रसादतः। हरिः ओं नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानाम् अवशिष्यम् अपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमस्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तरूपं नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचिर्द गायत्री छन्द्रः। श्री महागणपतिर्देवता। ओं गंगणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मुष्कध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्यौ प्रकृतेः पुरुषात्मपरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदरायिकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादात् शिशिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिर्युगधारिणे नमः। ॐ विष्णवे नमः। ॐ नमो भगवते वासुदेवाय श्रीपरमात्मने नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेकं परायणम् अस्तुवन्तः कं कर्मचन्तः प्रापुर्यो मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः
किं जपनमुच्यते जन्तुर्जन्मनिसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्त्वन्नाम सहस्रेण पुरुषसत्त्वतोत्थितः तमेव चार्च नित्यं भक्त्या पुरुषमव्ययं ध्यायन् अस्त्वन्नमस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्त्वन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् अस्तवैरचिन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादिवागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु पापभयापहं यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ओम विश्वं विष्णुर्वखट्कारो भूतभव्य भवत्प्रभु भूतकृद भूतभृद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोच्छर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणो भूतादिनिधिरव्ययः शंभो भावनो भर्ता प्रभो प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्त्वष्टा अस्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः स्कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभव अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृखा कपीरमेयात्मा सर्वयोगविनिःसृतः वशुर्वशुमनः सत्यः सोमात्मा शमितः शमः अमोघ पुण्डरीकाक्षो वृखकर्मा वृखाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महातपाः सर्वगः सर्वविद्वानो विश्वक्षेनो जनार्दनः वेदो वेदव्यंगो वेदांगो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यस्तुश्चतुर्दष्टु चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्राशुरमोघः सूचुरुर्जितः अतीन्द्रः संग्रह सर्गोर्धितात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः शूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षः शास्ता विश्रुतात्मा सुरारिः गुरुगुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वे वाचस्पतिरुदारधिः अग्रणी ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वह्निरनीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभिग्विभु सत्कर्ता सत्कृतः साधु जह्नुन्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृच्छुचिः सिद्धार्थ सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृखाहि वृखवो विष्णु वृखपर्वा वृखोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः अनैकरूपो बृहद्रूपः श्रीपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा
तापनः ऋद्ध स्पष्टाक्षरो मंत्रश्चंद्राशु भास्करद्युतिः अमृताशुद्भवो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनोनलः कामः कामकृत्कान्तः कामः कामप्रद प्रभो युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्र जिदनन्दजित इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुखो वृखः क्रोधः क्रोधकृत्कर्ता विश्वबाहो महीधरः अच्युतः प्रथितः प्राणः प्राणदो वा शुभानुजः अपां निधिरधिष्ठान प्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु रादिदेव पुरंदरः अशोकस्तारणस्तारः सुरः सौरिजनीश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृतः महद्भिरिद्धो वृद्धात्मा महाक्षो गरुणाध्वजः अतुलः शरभो भीमः शमयज्ञो हविर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवान् समितिञ्जयः विशरो रोहितो मार्गो हेतु दामोदरः सः महीधरो महाभागो वेगवान् विताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परद्वे परम अस्पस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमं वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोच्छजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षोद्विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णुः अस्तविष्टो भूधर्मयूपो महामख नक्षत्र में नक्षत्री क्षम क्षाम शमीहनः यज्ञो महेज्यश्च क्रतुः शत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुख सूक्ष्म सुघोष सुखदः सुहृत मनोहरोजित क्रोधो वीरबाहो विदारणः श्वापनः श्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मगुभ धर्मकृत धर्मे सद सच्चरमक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः गभस्तनेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो होरदक्षिणः सोमपोमृतपः सोमः पुरोजितः पुरुषोत्तमः विनयो जयः सत्यसंधो दाशारः शातुतां पतिः जीवो विनयितां साक्षी मुकुंदो मित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोन्तकः अजो महार्ह स्वभाव्यो जितामित्रः प्रमोदनः आनन्दोनन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गः कृतान्तकृतः महावराहो गोविन्दः सुसेणः कनकाङ्गरी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाश्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः सुधन्वा खण्डपरशुद्धारुणोद्रविणोप्रदः देवीस्पृक् सर्वदृग्व्यासो वाचस्पतिर्यो निजः त्रिशामा शामगः शामग निर्वाणं भेखजं भिषक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभांगः शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृखवाक्षो वृखप्रियः अनिवर्ते निर्वृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतांबरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकुत्रयाश्रयः स्वक्षः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छन्नसंशयः उदीर्णः सर्वतश्चूरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौर्यः शूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्दिश्य वपुः विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद ब्रह्मा ब्रह्म
ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तो महायज्वा महायज्ञो महाहविः अस्तभ्यः स्तवप्रियः स्तोत्रम् स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोवजस्तीर्थकरो वशुरेता वशुप्रदः वशुप्रदो वासुदेवो वशुर्वशुम्ना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः सुरसेनो यदुश्रेष्ठः सनिवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयोनलः दर्पः दर्पदो दृप्तो दुर्धरोत्था पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकोनैकः सवः कः किं यत् तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदे वीरः विस्मः शून्यो धृताशिरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृखो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यस्तु चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विधेयकपात समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंग सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा महाकृतकर्मा कृतागमः उद्भव सुंदरः सुंदो रत्ननाभ सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महानंदो महागर्तो महाभूतो महानिधि कुमुदः कुंदरः कुंदः पर्जन्यः पावनो नीलः अमृताशोमृतवपुः सर्वज्ञः सर्वतोमुखः शूलभः सोव्रतः सिद्धः शत्रुजी शत्रुतापनः न्यग्रोधोदुम्बरो अश्वत्थश्चारोरान्ध्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैधाः सप्तवाहन अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणो बृहत्कृशः स्थूलगुणभृन्निर्गुणो महान् अधृतस्वधृतश्वांश प्राङ्वंशो वंशवर्धनः भारवृत्कृतो योगी योगी सह सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयितात्मः अपराजितः सर्वशः नियंता नियमो यमः सत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिः भुग्विभो रविर्विरोचनः सूर्य सविता रविलोचनः अनंतो हुद्भुग्भोक्ता सुखदोनैकजोग्रजः अनिविष्णु सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रे विक्रमजुत्सासनः शब्दातिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वित्तभयः पुण्यश्रवणकीर्तनः उत्तारणदुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः संतो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्त श्री जित्युमन्युभयापः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाग्रहः ऊर्ध्वर्गः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञ यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः शंख वृन्नन्दकी चक्री शांगधन्वा गदाधर रथांग पाणिरक्षोभ्य सर्वप्रहरणायुधः ओम विष्णवे नमः ओम विष्णवे नमः ओम विष्णवे नमः।